महाभारतम् युद्धसन्नाहः। पाण्डवसेना कुरुक्षेत्रं प्रविश्य योग्ये स्थले स्थितवती। तत्र तृणकाष्ठजलप्रभृतीनाम् उत्तमव्यवस्था आसीत्। समीपे श्मशानं मन्दिरं ऋष्याश्रमः वा न आसीत्। कृष्णः अर्जुनः च अन्यैः कैश्चित् राजभिः सह गत्वा शिबिरनिर्माणप्रदेशं समग्रं परिशील्य आगतवन्तौ। दृष्टद्युम्नः सात्यकिः युयुधानश्च शिबिरनिर्माणार्थं भूमेः मापनं कृत्वा विविधस्थलनिश्चयं कृतवन्तः। हिरण्वतीनद्याः तीरे पाण्डवशिबिरं निर्मितम् अभवत्। शिबिरं परितः परिखा निर्मिता। सर्वेषु अपि शिबिरेषु जलस्य भोजनस्य च योग्या व्यवस्था उपकल्पिता। सहस्रशः शिल्पिनः वैद्याः च शिबिरस्थले उपस्थिताः। आयुधकवचादीनां मधुघृतादीनां च महान् सङ्ग्रहः कृतः। युधिष्ठिरः एकैकम् अपि शिबिरं गत्वा सर्वविधव्यवस्थां स्वयं परिशीलितवान्। पाण्डवैः कृतस्य शिबिरनिर्माणस्य वार्तां श्रुत्वा मन्त्रिराजाः सैन्येन सह आगत्य युद्धभूमौ उपस्थिताः अभवन्। अपरत्र हस्तिनापुरे कृष्णस्य निर्गमनसमनन्तरम् एव दुर्योधनः दुःशासन शकुनि कर्णादीन् आनीय अवदत्, कौरव-पाण्डवयोः मध्ये युद्धं प्रचलतु इत्येव कृष्णस्य आन्तरङ्गिकी अपेक्षा। अतः एव सः पाण्डवान् अस्मद्विरुद्धं परिवर्तयन् अस्ति। अस्माभिः अपि महता प्रमाणेन युद्धसन्नाहः करणीयः। भवन्तः वेगेन सैन्यं सज्जीकृत्य कुरुक्षेत्रे शिबिरव्यवस्थां कारयन्तु। खाद्यपदार्थानाम् आनयनस्य मार्गः कदापि शत्रुवशं यथा न गच्छेत् तथा व्यवस्था द्रष्टव्या। शिबिरस्थले पर्याप्तमात्रेण आयुधानि अन्यविधवस्तूनि च सङ्गृहीतानि भवन्तु। श्वः एव सेनायाः प्रस्थानं भवतु इति। कौरवाणाम् अपि शिबिराणि सन्नद्धानि जातानि। समग्रे हस्तिनापुरे सैनिकानां कोलाहलः उत्पन्नः। कौरवसैन्यं शिबिरप्रदेशं प्राप्तवती। उभयपक्षीयम् अपि युद्धसन्नाहं दृष्ट्वा कदाचित् युधिष्ठिरः चिन्तां प्राप्य कृष्णम् अवदत्, हे कृष्ण, वयं यादृशं प्रयत्नं कर्तुम् उद्युक्ताः स च किम् धर्मविरुद्धः न? वयम् अस्मद्बन्धून्, भ्रातॄन्, पितामहादीन् च मारयन्तः वंशस्य एव हानिं जनयन्तः किं न स्मः? एतस्मात् नरसंहाररूपात् युद्धात् न जाने कियन्तः निरपराधिनः प्राणैः वियुक्तः भवन्ति इति। कियत्यः भगिन्यः विधवाः भवन्ति इति। कियतीनां मातॄणाम् अङ्काः अपत्यशून्याः भवन्ति इति च। एतद्विषये धर्मशास्त्रस्य कः निर्णयः इति। तदा कृष्णः अवदत्, यदि कौरवाः न्याय्यं भागम् अस्मभ्यं दत्तवन्तः स्युः तर्हि वयं युद्धं न अचिन्तयिष्याम एव। यदि युद्धं न क्रियेत तर्हि अन्यायाधर्मादयः प्रवृद्धाः स्युः। अत्याचारपापादयः परिवृद्धाः भवेयुः। एतत् युद्धं धर्मस्य न्यायस्य च रक्षणार्थम्। अतः एव एतस्य अनिवार्यता इति। कृष्णस्य मुखात् एतत् श्रुत्वा धर्मराजः युद्धम् उद्घोषितवान्। एतेन समग्रे पाण्डवसैन्ये उत्साहसञ्चारः जातः। एतदनन्तरं युधिष्ठिरः भीमार्जुनौ अवदत्, वयं वंशस्य नाशं निवारयितुं वनवासम् अज्ञातवासं च कृतवन्तः। असङ्ख्यानि कष्टानि सोढवन्तः। किन्तु कौरवाः अस्माकम् आशयं न अवगतवन्तः। अस्माकं सर्वान् प्रयत्नान् ते दौर्बल्यसूचकान् भावितवन्तः। इदानीं तु युद्धम्
अपरिहार्यम् इत्यतः वंशनाशकालः सन्निहितः इति भाति। अस्माकं सर्वे प्रयत्नाः विफलाः। गुरुजनान् बान्धवान् च संहृत्य वयं यं विजयं प्राप्नुयाम सः किं सन्तोषाय भवेत्। न्यायान्यायनिर्णयः एव इतोपि अस्फुटः अस्ति इति। तदा भीमार्जुनौ उक्तवन्तौ मात्रा विदुरेण च यत् हितवचनम् उक्तं तस्मात् अन्यः धर्मः किं कोऽपि अस्ति। द्रौपद्याः अपमाननं यत् तैः कृतं तस्य प्रतीकारात् श्रेष्ठः धर्मः को वा अस्ति। मार्गदर्शकेन कृष्णेन बोधितात् इतरः धर्मः को वा स्यात्। अधर्मात्याचाराणां निवारकः परमश्रेष्ठः धर्ममार्गः को वा अन्यः स्यात्। युद्धे समुपस्थिते उभयसैन्ययोः अभिमुखं स्थितयोः युद्धात् अन्यः धर्मः क्षत्रियस्य को वा अस्ति। युद्धम् अपरिहार्यम् इत्यत्र विमितः न दर्शनीया इदानीम् इति। कृष्णः तयोः वचनं समर्थितवान्। अनन्तरदिने दुर्योधनः स्वपक्षीयत्वेन उपस्थितम् एकादशाक्षौहिणी सैन्यं तत्तत्सामर्थ्यानुसारं विभक्तवान्। उत्तमां सेनाम् अग्रे, मध्यमां मध्ये, सामान्याम् अन्ते च स्थापितवान् सः। खिन्नीभवतां रथां समीकरणार्थम् अपेक्षितानि काष्ठानि एकत्र सङ्गृहीतानि। सर्वेषु रथेषु बाणपूर्णाः तूणीराः स्थापिताः। विविधानि आयुधानि युद्धसामग्र्यादीनि च सङ्गृहीतानि। अनन्तरं दुर्योधनः एकादशाक्षौहिणी सैन्याय एकादशसेनापतीन् चितवान्। ते च कृपाचार्यः, द्रोणः, शल्यः, सैन्धवः, सुदक्षिणः, कृतवर्मा, अश्वत्थामा, कर्णः, भूरिश्रवाः, शकुनिः, बाह्लीकः च। अनन्तरं सः भीष्मं दृष्ट्वा करौ संयोज्य अवदत् महात्मन्, महती अपि सेना योग्यसेनापतेः अभावे जयसाधने सर्वथा असमर्था भवति। पूर्वं हैहयक्षत्रियान् विरुध्य ब्राह्मणाः युद्धम् उद्घोषितवन्तः आसन्। तदा वैश्यशूद्रादयः ब्राह्मणानां साहाय्यं कृतवन्तः। क्षत्रियाणां सैन्यम् अल्पप्रमाणकम् आसीत्। तथापि सर्वेषु अपि युद्धप्रयत्नेषु क्षत्रियपक्षस्य एव जयः। तस्य कारणं क्षत्रियपक्षस्य एकः एव सेनापतिः आसीत्। सः दक्षः अपि आसीत्। किन्तु अन्यपक्षस्य तु जात्यनिगुणं सेनापतयः द्वित्राः। अतः तेषां पराजयः भवति स्म। अन्ते ब्राह्मणाः एतत् रहस्यम् अवगत्य समर्थ्यं जनं सेनापतिपदे नियोज्य जयं प्राप्तवन्तः। भवान् नीतिशास्त्रज्ञः, पूज्यः, हितैषी, धर्मात्मा, अजेयः च अस्ति। अतः भवान् एव अस्माकं सैन्यस्य नेतृत्वं वहेत्। इन्द्रः देवान् यथा रक्षितवान् तथा वयं रक्षणीयाः भवता इति। एतां प्रार्थनां श्रुत्वा भीष्मः अवदत् सेनापतिपदस्वीकारः मम सम्मतः। किन्तु मया सूचितम् अंशद्वयं भवता अङ्गीक्रियते चेदेव अहं सेनापतिभारं वहेयम्। अहं पाण्डवेषु कस्यापि वधं न करिष्यामि। यावत् कर्णः रणरङ्गे भवति तावत् मया रणरङ्गस्य प्रवेशः न क्रियते च। कर्णः मयि ईर्ष्यावान् भवति सदापि। अतः आवयोः उभयोः उपस्थितिः युगपद्भवितुं नार्हति रणरङ्गे इति। एतत् श्रुत्वा कर्णः अवदत् राजन्, माम् अपेक्षया पश्यन्तम् एतं धिक्कर्तुम् इच्छामि। अतः यावत् एषः जीवति तावत् अहं रणरङ्गं न प्रवेक्ष्यामि इति। एतदनन्तरं दुर्योधनः शास्त्रोक्तक्रमेण भीष्मं सेनापतिपदे अभिषिक्तवान्। तदीयः भ्राता महती सेना च तम् अनुसृत्य रणरङ्गम् अगच्छत्। युद्धारम्भवार्ता बलरामेणापि श्रुता।
अतः सः यादववीर्यैः सह पाण्डवशिबिरम् आगतवान्। पाण्डवाः सर्वे राजानः कृष्णः च तं महता आदरेण स्वागतीकृतवन्तः। बलरामः द्रुपदादीन् नमस्कृतवान्। पाण्डवैः दर्शिते आसने उपविश्य सः अवदत्, अचिरात् एव घोरं युद्धम्, प्रजानां विनाशः च भविष्यति। एतस्य निवारणार्थं न दृश्यते कोऽपि उपायः। अतः एतावत्तु आशासे यत् भवन्तः अविकलाङ्गाः सन्तः जीवन्तु इति। पाण्डवाः यथा तथा कौरवाः अपि मम बान्धवाः। मया कृष्णः बहुधा निवेदितः यत् कौरव-पाण्डवयोः विषये समाना प्रीतिः भवतु इति। किन्तु कृष्णः भवत्सु पाण्डवेषु एव अधिकां प्रीतिं दर्शयति। अतः मम वचनं तस्मै न अरोचत। भीमः दुर्योधनश्चापि मत्तः एव गदाप्रयोगशिक्षणं प्राप्तवन्तौ। अतः तौ उभौ अपि मम प्रियौ एव। एतस्मिन् युद्धे कृष्णस्य साहाय्यं प्राप्य पाण्डवाः जयं प्राप्स्यन्ति। किन्तु अहं पाण्डवानां यथा तथा कौरवाणाम् अपि विनाशं द्रष्टुं न इच्छामि। अतः अहं सरस्वतीनदीतीरे स्थितानि तीर्थस्थानानि द्रष्टुं गमिष्यामि इति। एतावत् उक्त्वा बलरामः तीर्थयात्रार्थं निर्गतवान्। तेषु एव दिनेषु रुक्मिण्याः सहोदरः रुक्मिः अक्षौहिणीसैन्येन सह पाण्डवशिबिरम् आगतवान्। युधिष्ठिरस्य सत्कारादिकं प्राप्य सः पूर्णायां राजसभायाम् अर्जुनम् अवदत्, अर्जुन, एतस्मिन् युद्धे मम साहाय्यम् आवश्यकं चेत् वदतु। अहं शत्रून् समूलं नाशयिष्यामि। मां सम्मुखीकर्तुं कोऽपि न समर्थः। सर्वे भवत्पक्षीयाः राजानः अत्रैव सुखेन तिष्ठन्तु। अहं कृपद्रोणादीनान् जित्वा भवद्राज्यं भवते प्रतिदास्यामि इति। एतत् श्रुत्वा अर्जुनः हसन् उक्तवान्, हे वीरवर, युद्धस्य नाम श्रुत्वा भयं किमर्थं प्राप्येत मया? गन्धर्वान् यदा अहं जित्वा दुर्योधनबन्धुविमुक्तं कृतवान् तदा मम सहायकः कोऽपि न आसीत्। खाण्डववनदहनकाले, विराटस्य गवां प्रतिसङ्ग्रहकाले वा अन्यसाहाय्यस्य प्रतीक्षा मया न कृता। अतः साहाय्यकरणेच्छा अस्ति चेत् अन्यं कञ्चित् उपकरोतु, अथवा अत्रैव स्थित्वा मम बाहुबलं किञ्चित् पश्यतु इति। एतदनन्तरं रुक्मिः महत्या सेनया सह दुर्योधनस्य समीपं गतवान्। तत्रापि आत्मप्रशंसा तेन कृता। दुर्योधनः अपि रुक्मेः साहाय्यस्वीकारं निराकृतवान्। अतः रुक्मिः ततः अपि प्रतिगतवान्। एवं बलरामः रुक्मिः च कुरुक्षेत्रयुद्धे सहभागिनौ न जातौ। अन्ये सर्वे राजानः कञ्चित् एकं पक्षम् अवलम्ब्य युद्धं कृतवन्तः। हिरण्वतीनद्याः तीरे स्थितं पाण्डवशिबिरं प्रति दुर्योधनः शकुनेः पुत्रम् उलूकं दूतरूपेण प्रेषितवान्। सः युधिष्ठिराय, भीमाय, अर्जुनाय, कृष्णाय, नकुलसहदेवयोः कृते च दम्भपूर्णं सन्देशं प्रेषितवान् आसीत्। युधिष्ठिर, भवान् रुद्राक्षधारी कपटमार्जारः इव। भवतः सर्वोऽपि व्यवहारः कपटतापूर्णः। सहनमात्रः भवता जगतः वञ्चनार्थं व्यप्यते। क्षत्रियकुलजातेन युद्धं खलु चिन्तनीयम्। अतः एव भवता यदा पञ्चग्रामाः प्रार्थिताः तदा मया निराकृतिः प्रदर्शिता। युद्धे भागम् ऊढ्वा स्वस्य क्षत्रियकुलजातत्वं प्रमाणीकरोतु भवान्। हे कृष्ण, भवान् अस्माकम् आस्थाने इन्द्रजालम् अवलम्ब्य किमपि विचित्रं रूपं दर्शितवान्। तेनैव रूपेण युद्धक्षेत्रम् आगच्छतु। कोऽपि वीरः मायारूपं दृष्ट्वा भीतः न भवति। पाण्डवाः विजयिनः सन्तः स्वराज्यं यथा प्रतिप्राप्नुयुः तथा करिष्यामि इति सर्वत्र उद्घोष्यते खलु भवता।
शस्त्रं गृहीत्वा रणरङ्गम् आगत्य सजीवं स्थातुं शक्यं चेत् एव अग्रिमपदस्य चिन्तनं वरम्। भीम, लम्बोदरः भवान् कथं वा युद्धं कुर्यात्? विराटस्य पाकशालायां भवतः पौरुषं सर्वैः दृष्टम् एव। धृतराष्ट्रपुत्रान् सर्वान् संहरिष्यामि इति भवता प्रतिज्ञा कृता इति श्रुतम्। रणरङ्गम् आगत्य सजीवं कथं स्थातव्यम् इति आदौ चिन्तयतु। एतया एव शैल्या तेन अर्जुनाय नकुलसहदेवयोः कृते धृष्टद्युम्नाय च सन्देशः प्रेषितः आसीत्। उलूकः तान् अपि सन्देशान् श्रावितवान्। दुर्योधनस्य सन्देशं श्रुत्वा पाण्डवपक्षीयाः सर्वे क्रुद्धाः। अतः ते उलूकम् उक्तवन्तः, दुर्योधनः मधुरार्थं बालः इव युद्धार्थं त्वरते, युद्धस्य फलविषये न चिन्तयति। अस्तु, वयं तस्य इच्छाम् अवश्यं पूरयिष्यामः, युद्धस्य दुष्फलम् अपि दर्शयिष्यामः इति। उलूकं प्रति प्रेष्य युधिष्ठिरः दृष्टद्युम्नः च स्वसेनां युद्धक्षेत्रं प्रति आनीतवन्तौ। केन सह कः युद्धं कुर्यात् इति निर्णीतम्। कर्णम् अर्जुनः, दुर्योधनं भीमः, शल्यं धृष्टकेतुः, कृपाचार्यम् उत्तमौजाः, अश्वत्थामानं नकुलः, कृतवर्माणं शैब्यः, सैन्धवं युयुधानः, भीष्मं शिखण्डी, शकुनिं सहदेवः, वृक्षसेनम् अभिमन्युः, त्रिगर्तान् उपपाण्डवाः च सम्मुखीकुर्युः इति निश्चितम्। द्रोणाचार्यं धृष्टद्युम्नः सम्मुखीकुर्यात् इत्यपि निर्णीतम्। एवं कौरववीराणां प्रतियोद्धॄन् निश्चित्य धृष्टद्युम्नः पाण्डवसेनायाः व्यूहरचनां कृतवान्। कौरवसेनायाः नेता भीष्मः दुर्योधनस्य अपेक्षायाः अनुगुणं दलद्वयस्यापि महावीराणां स्तरं निश्चितवान्। कौरवपक्षे कृतवर्मा, शल्यः, सैन्धवः, कृपाचार्यः, अश्वत्थामा, द्रोणः, बाह्लीकः च अतिरथाः। अश्वत्थामा प्राणरक्षणव्यामोहवान् अस्ति, अन्यथा तत्सदृशः महायोद्धा अन्यः न स्यात् एव। वृषसेना अलम्बुसः नाम राक्षसः च महारथौ। सुदक्षिणः, नीलः, शकुनिः, विन्दः, अनुविन्दादयः च एकरथाः। कर्णः कवचकुण्डलादिभिः विहीनः गुरुशापग्रस्तश्च अस्ति, अतः सः रथिनां गणे न परिगण्यते। सः अर्धरथत्वेन परिगणनीयः। पाण्डवानां गणे पञ्चपाण्डवाः अतिरथाः। अर्जुनसदृशः योद्धा पक्षद्वये अपि कोऽपि अन्यः नास्ति। तं सम्मुखीकर्तुं द्रोणाचार्यस्य मम च सामर्थ्यं यद्यपि अस्ति, किन्तु आवां वृद्धौ। अभिमन्युः, सात्यकिः, उत्तमौजाः, युधामन्युः, शिखण्डी, धृष्टद्युम्नः, सत्यजित्, घटोत्कचः च अतिरथाः। पञ्च उपपाण्डवाः महारथाः, विराटः, द्रुपदः, शिशुपालपुत्रः धृष्टकेतुः चापि महारथाः एव इति अनुवर्तते।